शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयातितरतश्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं दाभत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतभिः शुश्रूषभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेदि तन्मयतयोतरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपितदर्शदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतै महद्भिर्य इमा पुरो विभु निर्माय शेदे यदमूषु पूरुषः पुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अद त्रयोविंशतितमोऽध्यायः। श्रीशुक उवाच अदत्तस्मात् परदस्त्रयो दशलक्षयोजनान्तरतो यत्तद्विष्णोः परमं परमभिवदन्ति यत्र महाभागवतो ध्रुवोत्तानपाधिरग्निनेन्द्रेण प्रजापतिना काश्यपेन धर्मेण च समकालयुद्भिः समबहुमानं दक्षिणतः क्रियमाण इदानीमपि कल्पजीविनामाजीव्य उपास्ते तस्येहानुभाव उपवर्णितः। स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनिमिषेण अव्यक्तरं हसा भगवता कालेन भ्राम्यमाणानां स्थाणुराविवाष्टम्ब ईश्वरेण विहित शश्वतभासते। यदा मेढीस्तम्भ आक्रमणपशवः संयोजिता स्त्रीभिः नवसवनैर्यस्तास्थानं मण्डलानि चरन्त्येवं भगणाग्रदादाय एतस्मिन्नन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवमेवालम्ब्य वायुनोदीर्यमाणो आकल्पान्तं परिचक्रमन्ति नभसि यथा मेघा शेनादयो वायुवशाः कर्मसारथयः परिवर्तन्ते एवं ज्योतिर्गणाः प्रकृतिपुरुषसंयोगानुगृहीताः कर्मनिर्मितगतयो भुवि न पतन्ति। केचनैतज्ज्योतिरनीकं शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्ति। यस्य पुच्छाग्रे अवाकशिरसः कुण्डलीभूतदेवस्य ध्रुव उपकल्पितस्य तस्य लाङ्गूले प्रजापतिरग्निरोन्द्रो धर्म इति पुच्छ मूले दादा विदादा च कट्यां सप्तर्षयः तस्या दक्षिणावर्तकुण्डलीभूत शरीरस्य यानि उदयगणानि दक्षिणपार्श्वे तु नक्षत्रत्यानुपकल्पयन्ति दक्षिणायनानि तु सव्ये। यदा शिशुमारस्य कुण्डलाभोग सन्निवेशस्य पार्श्वयोरुभयोर अपयवयाः समसङ्ख्या भवन्ति। पृष्ठे त्वचवीधि आकाशगङ्गा चोदरतः पुनर्वसुपुष्य दक्षिणवामयोः शोण्याराद्राश्लेषे च दक्षिणवायामोः पश्चिमयोः पादयोरभिजिदुत्तराशारे दक्षिणवाय
वामयोर्नासिकयोर्यथा सङ्ख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठा मूलं च दक्षिणवामयोः कर्णयोर्मखाधीन् अष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्ववक्ऋषु युञ्जीत तदैव मृगशीर्षादीन्युदगयनानि दक्षिणपार्श्ववङ्कृषु प्रादिलोमेन प्रयुञ्जीत शतभिषा ज्येष्ठे स्कन्धयोर्दक्षिणवामयोर्न्यसेत् उत्तरायणावगस्तिरधराः नौ यमो मुखेषु च अङ्गारकः शनैश्चर उपस्थे बृहस्पतिः कगुदि वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुशना स्तनयोरश्विनौ बुधप्राणापानयो राहुर्गळे केदवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः एतदु हैव भगवतो विष्णोर्सर्वदेवतामयां रूपमहरसः सन्ध्यायां प्रयदो वागत्यो निरीक्षमाण उपतिष्ठेत नमो ज्योतिर्लोकाय कालाय नायानिमिषां पदये महापुरुषयाम् अभिधीमहीति ग्रहक्षतारामयमादिदैविकं पापापकं मन्त्रकृतान्त्रिकालं नमस्यदस्मरदो वा त्रिकालं नश्येत तत्कालजमाशु पापम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे शिशुमारसंस्थावर्णनं नाम त्रयोविंशतितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।